Hare Krishna, everyone. Hare We are learning Rama Raksha Stotram. We have completed two verses from the main shlokas. Today we will commence from the third verse. All of you repeat after me. Sasituna Sasiduna Dhanurbana Dhanurbana Panim Panim Naktam Naktam Charantakam Charantakam Swalilaya Swalilaya Leelaya Jagatratum Jagatratum Avirbhutam Avirbhutam Ajam Vibhum. Ajam Vibhum. Sasituna Dhanurbana Sasiduna Dhanurbana Panim Naktam Charantakam Panim Naktam Charantakam Swalilaya Jagatratum Leelaya Jagatratum Avirbhutam Ajam Vibhum. Avirbhutam Ajam Vibhum. Sasituna Dhanurbana Panim Naktam Charantakam Sasiduna Dhanurbana Naktam Charantakam Swalilaya Jagatratum Avirbhutam Ajam Vibhum. Swalilaya Jagatratum Avirbhutam Ajam Vibhum. Sasituna Dhanurbana Panim Naktam Charantakam Swalilaya Jagatratum Avirbhutam Ajam Vibhum. Sasiduna Dhanurbana Panim Naktam Charantakam Avirbhutam Ajam Vibhum. Let us see the translation. Let us meditate on Lord Rama, who has a sword, bow, and arrows, who playfully kills the Rakshasas, who incarnated himself on his own wish to protect the earth. Repeat after me. Sasitona Dhanurbana Sasiduna Dhanurbana Sasitona Dhanurbana Sasiduna Dhanurbana Panim Naktam Charantakam Panim Naktam Charantakam Panim Naktam Charantakam Panim Naktam Charantakam Swalilaya Jagatratum Swalilaya Jagatratum Swalilaya Jagatratum Swalilaya Jagatratum Avirbhutam Ajam Vibhum. Avirbhutam Ajam Vibhum. Avirbhutam Ajam Vibhum. Avirbhutam Ajam Vibhum. Sasitona Dhanurbana Panim Naktam Charantakam Sasiduna Dhanurbana Panim Naktam Charantakam Sasitona Dhanurbana Panim Naktam तं चरान्तकम्। आसितोणधनुर्बाणपाणिं चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। लीलया जगत्तातुं जं विभुम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। जं विभुम् सासितोणधनुर्बाण पाणिं नक्तं चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। आसितोणधनुर्बाणपाणिं लीलया जगत्तातुं आविर्भूतं विभुम् सासितोणधनुर्बाण पाणिं नक्तं चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। आसितोणधनुर्बाणपाणिं नक्तं चरान्तकम् लीलया जगत्तातुं आविर्भूतम् अजं विभुम्। Verse number 4. ये word break हर शब्द यहाँ नहीं। Anyway, Ram रक्षाम राम रक्षां पठेत् पठेत् प्राज्ञः प्राज्ञः पापघ्निं पापघ्निं सर्वकामदां सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजः। It is actually Dasharath Atmajaha, but when we pronounce it will be Dasharathatmajaha. Okay. Rama Raksham Pathet Prajnaha Rama रक्षां पठेत् प्राज्ञः Papagnim Sarvakamadam Shiro me Raghava Patu Bhalam Dasharathatmajaha. Now when we say entire line, Prajnaha will become Prajna. Rama Raksham Pathet Prajna Papagnim Sarvakamadam. Rama रक्षां पठेत् प्राज्ञः सर्वकामदां Shiro me Raghava Patu Bhalam Dasharathatmajaha. शिरो मे राघव बालं दशरथात्मजः। Rama Raksham Pathet Prajna Papagnim Sarvakamadam Kamadam Shiro me Raghava Patu Bhalam Dasharathatmajaha. राम रक्षां So in the first part, the normal position, we will not pause. Therefore, we will learn it as prajna only. Okay. Rama raksham pathet pa prajna. Rama रक्षां पठेत् Rama raksham pathet prajna. Rama रक्षां पठेत् Papagnim sarvakamadam. पापघ्नीं सर्वकामदां Papagnim sarvakamadam. पापघ्नीं सर्वकामदां Shiro me Raghava patu. शिरो मे राघव पातु Shiro me Raghava patu. शिरो मे राघव पातु Bhalam dasharathatmajah. बालं दशरथात्मजः Bhalam dasharathatmajah. बालं दशरथात्मजः Rama raksham pathet prajna papagnim sarvakamadam. Rama रक्षां पठेत् पापघ्नीं सर्वकामदां Rama raksham pathet prajna papagnim sarvakamadam. Rama रक्षां पठेत् पापघ्नीं सर्वकामदां Shiro me Raghava patu bhalam dasharathatmajah. शिरो मे राघव पातु बालं दशरथात्मजः Shiro me Raghava patu bhalam dasharathatmajah. शिरो मे राघव पातु दशरथात्मजः Rama raksham pathet prajna papagnim sarvakamadam. Shiro Raghava patu bhalam dasharathatmajah. Rama रक्षां पापघ्नीं सर्वकामदां राघव पादु बालं दशरथात्मजः Rama raksham pathet prajna papagnim sarvakamadam. Shiro me Raghava patu bhalam dasharathatmajah. Rama रक्षां पठेत् सर्वकामदां मे राघव पादु बालं दशरथात्मजः। इसका meaning रह गया था. I will read it now. The wise one should chant Rama Raksha Stotram, so all his sins are burned and his desires are fulfilled. Let Raghava protect my head. Let Lord Rama, the son of Dasharatha, protect my forehead. Verse number 5. Kausalyeyo कौसल्येयो दृशौ दृशौ दृशो नहीं है, दृशौ। Whatever is written in English is more correct. That's where I have made correction. Patu पातु Vishwamitra Vishwamitra प्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः कौसल्येयो दृशौ पातु विश्वामित्र प्रिय श्रुति घ्राणं पातु मखत्रात मुखं सौमित्रिवत्सलः कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुति घ्राणं पातु मखत्रात मुखं सौमित्रिवत्सलः घ्राणं पातु मखत्रात मुखं सौमित्रिवत्सलः कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुति घ्राणं पातु मखत्रात मुखं सौमित्रिवत्सलः कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुति घ्राणं पातु मुखं सौमित्रिवत्सलः. Second line, first part, it is Makatrata. Okay, not Makatrat. I also made a mistake. Okay, let us see the translation. Let Rama, son of Kausalya, protect my eyes. Let Rama, the one who is dear to Vishwamitra, protect my ears. Let Rama, the protector of sacrifices, yajnams, protect my nose. Let Rama, the one who is dear to Lakshmana, protect my face. Kausalyeyo drishau patu Kausalyeyo drishau patu Vishwamitra Priya Shruti Vishwamitra Priya Shruti Vishwamitra Priya Shruti Vishwamitra Priya Shruti घ्राणं पातु मखत्राता घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः मुखं सौमित्रिवत्सलः कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुति कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुति कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुति कौसल्येयो दृशौ पातु विश्वामित्र प्रियश्रुति। घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः। घ्राणं पातु मकत्राता सौमित्रिवत्सलः। घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः। घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः। कौसलेयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः। कौसलेयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मकत्राता मुखं सौमित्रिवत्सलः। Verse number 6. जिह्वां जिह्वां विद्या विद्या निधिः निधिः पातु पातु कण्ठं कण्ठं भरत भरत वन्दितः वन्दितः स्कन्धौ स्कन्धौ दिव्य दिव्य आयुधः आयुधः पातु पातु भुजौ भुजौ भग्नेश भग्नेश कार्मुकः। कार्मुकः। जिह्वां विद्यानिधि पातु जिह्वां विद्यानिधि जिह्वां विद्यानिधि पातु जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातु स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः भुजौ भग्नेशकार्मुकः। जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः। जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः। स्कन्दौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। स्कन्दौ दिव्यायुधः भुजौ भग्नेशकार्मुकः। जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ विघ्नेशकार्मुकः. Let's see the translation. Please mute the person who is talking. Let Rama, who is the wealth of knowledge, protect my tongue. Let Rama, the one who is saluted by Bharata, protect my throat. Let Rama, the one who has celestial weapons, protect my shoulders. Let Rama, the one who broke Shiva's bow, protect my arms. Jivvam vidyanidhi patu. जिह्वां विद्यानिधि पातु. Jivvam vidyanidhi patu. जिह्वां विद्यानिधि पातु. Kantham bharatavanditah. कण्ठं भरतवन्दितः. Kantham bharatavanditah. कण्ठं भरतवन्दितः. Skandau divyayudha patu. स्कन्धौ दिव्यायुधः पातु. Skandau divyayudha patu. स्कन्धौ दिव्यायुधः पातु. Bhujau bhagneshakarmukah. भुजौ भग्नेशकार्मुकः. Bhujau bhagneshakarmukah. भुजौ भग्नेशकार्मुकः. Jivvam vidyanidhi patu kantham bharatavanditah. जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः. Jivvam vidyanidhi patu kantham bharatavanditah. जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः. Skandhau divyayudha patu bhujau bhagneshakarmukah. स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः. Skandhau divyayudha patu bhujau bhagneshakarmukah. स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः. Jivvam vidyanidhi patu kantham bharatavanditah. Skandhau divyayudha patu bhujau bhagneshakarmukah. जिह्वां विद्यानिधि पातु कण्ठं भरतवन्दितः. स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः. Jivvam vidyanidhi patu kantham bharatavanditah. Skandhau divyayudha patu bhujau bhagneshakarmukah. जिह्वां विद्यानिधि पादो भरतवन्दितः स्कन्धौ दिव्यायुधपादो भुजौ भग्नेशकामुकः। Verse number 7. Karau Sitapatihi Patu Hridayam Jamadagnyajit थोड़ा ये शब्द ट्विस्ट है। जमदग्न्यजित अभी मैं जो बोल रहा हूँ उतना ही बोलो। अजित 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 यजित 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 न्यजित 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 जमदग्न्यजित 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 जमदग्न्यजित। इस प्रकार प्रैक्टिस करना बाद में। मध्यम पातु करध्वंसी नाभिं जाम्बवद् आश्रयः करौ सीतापति पातु हृदयं जमदग्न्यजित् मध्यं पातु करध्वंसी नाभिं जाम्बवद् आश्रयः करौ सीतापति पातु हृदयं जमदग्नि। Wait wait, be patient. करौ सीतापति पातु हृदयं जमदग्न्यजित् करौ सीतापति जमदग्न्यजित् मध्यं पातु करध्वंसी नाभिं जाम्बवद् आश्रयः मध्यं पातु करध्वंसी नाभिं जाम्बवद् आश्रयः करौ सीतापति पातु हृदयं जमदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवद् आश्रयः करौ सीतापति हृदयं जामदग्न्यजित् मध्यं पातु करध्वंसी नाभिं आश्रयः। Let Rama, husband of Sita, protect my hands. Let Rama, the one who won over Parashurama, son of Jamadagni, protect my heart. Let Rama, the one who killed Khara, protect the middle part of the body. Let Rama, the one who provided refuge to Jambavan, protect my navel. Karau Sitapati Patu. Karau Sitapati Patu. Karau Sitapati Patu. Karau Sitapati Patu. Hridayam Jamadagnyajit. Hridayam Jamadagnyajit. हृदयं जमदग्न्यजेत्। जमदग्न्यजित्। मद्यं पातु खरध्वंसी। पातु करध्वंसी। मध्यं पातु खरध्वंसी। मद्यं पातु करध्वंसी। नाभिं जाम्बवद् आश्रयः। नाभिं जाम्बवद् आश्रयः। नाभिं जाम्बवद् आश्रयः। जाम्बवद् आश्रयः। करौ सीतापतिः पातु हृदयं जमदग्न्यजेत्। करौ सीतापतिः जमदग्न्यजित्। करौ सीतापतिः पातु हृदयं जमदग्न्यजेत्। करौ सीतापतिः जमदग्न्यजित्। मद्यं पातु खरध्वंसी नाभिं जाम्बवद् आश्रयः। मद्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। मध्यं पातु खरध्वंसी नाभिं जाम्बवद् आश्रयः। मद्यं पातु खरध्वंसी जाम्बवदाश्रयः। पूरा श्लोक। करौ सीतापतिः पातु हृदयं जमदग्न्यजेत्। मध्यं पातु खरध्वंसी नाभिं जाम्बवद् आश्रयः। करौ सीतापतिः पातु हृदयं जमदग्न्यजित्। मद्यं पातु खरध्वंसी नाभिं जाम्बवद् आश्रयः। करौ सीतापतिः पातु हृदयं जमदग्न्यजेत्। मध्यं पातु खरध्वंसी नाभिं जाम्बवद् आश्रयः। करौ सीतापतिः पातु हृदयं जमदग्न्यजित्। मद्यं पातु खरध्वंसी नाभिं जाम्बवद् आश्रयः। आज सीखा हुआ श्लोक एक बार रिवीजन होगा। वर्स नंबर 327। सासितोणधनुर्बाण पाणिं नक्तं चरान्तकं स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुम्। रामरक्षां पठेत् प्राज्ञ पापग्नीं सर्वकामदां। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्दौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जमदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवत् आश्रयः। Repeat after me. Hare Krishna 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 Hare Hare. Hare Krishna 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 Hare Hare. Hare Rama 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 Hare Hare. Hare Rama Hare Rama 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 Hare Hare.